विश्वतोमुखः विश्वेश्वरो विश्वयो निर्नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महाबुद्धिर्महात्मा सुमहावलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भवित्मात्मा अमरा श्रेष्ठो रुचिष्णु पातशासनः
अश्वान् हनुमस्कर्य कारणं तेजसंनिधिः असङ्गवामि तिग्मांशूर् धर्मदि दीप्तधीदितिः सहस्रधिति दिग्भग्नः सहस्रंशो दिवाकरः गवस्तिमान् विदितिमान् षड्विमान् अतुलद्युतिः भास्करः सुरकार्याज्ञ सुरपतिर्बहु योगवच संपतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्ति बृहस्पतिः अहिमानुजितो धीमान् अम्युक्तो कीर्तिवर्धनः महावैद्य गणपति गणेशो गणनायकः तीव्रप्रतापनस्तापि तापनो विश्वतापनः कार्ताश्वरो ऋषिकेशः पद्मनन्दो विनन्दितः पद्मनाभो मृताहारः स्थितिमान् पितुमन्नवः अनाद्योऽन्तोऽच्युतो विश्वो विश्वामित्रो गृणी विराट् अम्युक्तो कवची वाङ्मी कञ्चुकी विश्वभावनः केतुर्धर्मरतिः संहर्ता सयन्मो यमः स्प्रणतार्तिहरो वादी सिद्ध्यकार्यो जनेश्वरः नभो विगाहनः सत्तः तामसः सुमनोहरः हरि हरि हर्यो वायु ऋतु कालनद्धूतिः सुखसेव्यो महातेजा जगतां मन्त्रकार हेतु प्रभाकरः सहस्रतल आयुष्मान् आरोष सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याण कल्पिनाम्बरः आरोग्य कर्मणां सिद्धि वृद्धिर्सिद्धिविहस्पतिः हिरण्यरेत आरोग्यं वित्तान् बन्धुर्भूतो महान् प्राणवान् धृतिमान् धर्मो सर्वसः सर्वशत्रुनिवारणः प्रांशुर्विद्योतनो द्योतोः सहस्रकिरणः कृतिः केयुर्भूषणोद्भाषी भाषितो भाषणो नलः षडण्यतिहरो होता अद्युतः खगसत्तमः सर्वदूतो महाद्योतोः सर्वदूतीकरो मलः प्रसन्नात्मा प्रशान्तः प्रसमप्रियः उदारकर्मसूनाय सुवर्चावर्चसोज्ज्वलः वर्चस्विवर्चशामीशस्त्रैलोक्येषु वशानुगः तेजस्वीषु शयंवर्णीवर्णाध्यक्षुबलप्रियः यशस्वी वेदनिलयस्य तेजस्वी प्रकृतिस्थितः आकाशगः शिख्रगतिराशुकः श्रुतिमान् खगः गोपतीर्कः देवेशो गोमानेकः प्रभञ्जनः जनिता प्रजगण्डीवो दीपः सर्वप्रकाशकः कर्मसाक्षी योगनित्यो नभस्वान् असुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमालि सुमति कृतातीथो विशेषतः शिष्टाचारः शुभाकारः स्वचाराचार तत्परः मन्दरो माठरो रेणुः गोवनः पक्षिणां गुरुः स्वविशिष्ट विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेता प्रियो ज्ञायः सर्ववेदप्रवीतात्मा सर्ववेदोकयालयः वेद
क्षणो दक्ष इन्द्रः मृत्युः प्रियदर्शनः अश्विनो वेदनीलयो वेदवित् विदिताशयः प्रभाकरो जीतरीपुः सुजनो ऋणसारथिः कुबेरसुरथो स्कन्धो महितो विहितो गुहः ग्रहराजो ग्रहपतिर्ग्रहनक्षत्रमण्डनः भास्करः सततानन्दो नन्दनो नन्दिवर्धनः मङ्गलोपत्य मङ्गलवान् मङ्गलो मङ्गलापः मङ्गलचारचरितः शीर्णः सर्वव्रतो व्रतिः चतुर्मुखपद्ममाली भूतात्मा प्रणतार्थितः अकिञ्चनः सत्यसन्धो निर्गुणो गुणवान् गुणी सम्पूर्णः पुण्डरीकाक्षो विधेयो युगतत्परः सहस्रं श्रुतपतिः सर्वसं सुमतिः सुभा सुभामनो माल्यदामा गृतहारो हरिप्रियः ब्रह्म प्रचेत प्रतीर्थ प्रतीतात्मा स्थिरात्मकः शतबिन्दु शतमघो गरियाण अनलप्रभुः धीरो महत्करो धन्यः पुरुषो पुरुषोत्तमः विद्याधराधिराजो हि विद्यावान् भूतिदस्थितः अनिर्देश्य वपुः श्रीमान् विश्वात्मा बहुमङ्गलः सुस्थितः सुरथ स्वर्णो मोक्षधारणिकेतनः निर्दन्दो दन्दहासर्गः सर्वगसं प्रकाशयः दयालु शुष्मरी शान्ति हेम खेम स्थितिप्रियः भूतरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराः प्रियकृत् दाता भोक्ता भयप्रदः चतुर्वेदधरो नित्यो विनिद्रो विविधाशनः चक्रवर्ती धृतिकर सम्पूर्णो हतमहेश्वरः विचित्र रथ एकाकी सप्त सप्तिः परात्परः सर्वोदधि स्थितिकारः स्थितिस्थेय स्थितिप्रियः निष्कलः पुष्करनीभो वसुमान् वसवप्रियः वसुमान् वासवस्वामी वसुराता वसुप्रदः बलवान् ज्ञानवंस्तत्त्वम् ओङ्कारस्त्रिषु संस्थितः सङ्कल्पयो निधिर्नकृत् भगवान् करणाब्बः नीलकण्ठो धनाध्यक्षश्चतुर्वेदप्रियंवदः वषट्कारो हुतङ्होता स्वाहकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः स्वर्णाङ्गक्षपनो वायु सुरसुर नमस्कृतः विग्रहो विमलो विन्दुर्विशुको विमलत्वतिः दोति दोतनो विद्वान्
चितंबर एकनाथो रथाधीश शनैश्चर पितासित वैवशत्व गुरु सहस्रनाम स्तोत्रम् सम्पूर्णम्।